सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। आदौ पूज्यानां श्रीचरणानां चरणारविन्देषु प्रणतततिं समर्पयामि। ओम नमः सदसे सदसस्पतये। अयि भो मान्याः, आज मैं संस्कृत और हिंदी दोनों भाषा माध्यम से यथाशक्ति निरूपण करता हूँ। श्री शंकर भगवत्पादानां स्तोत्रवाङ्मये जीविनां अर्थात तत्रापि मानवानां जनन मरणयोः स्वरूपं पुनर्जन्म अवताराणांच विषये कथं निरूपितमस्ति। सामाजिकानामस्माकं तज्ज्ञानं कथम् उपकरोति इति विषयमधिकृत्य मृत्युंजय समारोह सत्रे अद्य मया किंचित प्रस्तूयते। आज मैं मानवों का जनन मरण आदि विचार में किंचित प्रस्तुत करता हूँ। स्तोत्रम नाम देव गुरुवादीनां गुणकथनम। स्तुति यानी स्तोत्र प्रशंसा होता है, प्रशंसा से संतुष्ट होते हैं, हम भी संतुष्ट होते हैं, इसी तरह देवगण भी संतुष्ट होते हैं। इसीलिए प्रार्थना स्तोत्रम ऐसे कहते हैं। यहाँ श्री भगवत्पाद की कृतियों में शास्त्र विचार ही मधुर रूपेण स्तोत्र में निरूपित है। अतएव तेषां बह्व्यः स्तुतयः प्रकरण ग्रंथ सदृशा एव शोभन्ते। प्रकरण ग्रंथ के बारे में कल हम सुने हैं। शास्त्रैकदेश संबद्धम शास्त्र कार्यांतरे स्थितम, ऐसे कहते हैं प्रकरण ग्रंथ को। ये स्तोत्र प्रकरण ग्रंथ की ही तरह होते हैं भगवत्पाद की, क्योंकि शास्त्र विचार तत्र प्रतिपादित है। परम स्तोत्रेषु नमः इत्यादि पदैः पृथ्वीभावः सूचितो वर्तते। नमामि इत्यादि पदों से ये पद्य लिखा है, इसीलिए स्तोत्र कहते हैं। भगवत्पाद के अनेक स्तोत्र वैसे होते हैं। पृथ्वी भाव यानी विनम्रता, विनय प्रकटनम। अधुना विषयम् अधिकृत्य किंचित विमर्शं कुर्मः। विचित्रे अस्मिन् प्रपंचे जनन मरणयोः मध्ये विद्यमानः कालः एव सामाजिकैः अस्माभिः जीवनम् इति नाम्ना कथ्यते। जनन मरण के बीच होते हैं या काल होते हैं ना, उसको ही जीवन कहते हैं। तच्च समीचीनमेव भवति, ठीक ही है। यतः सामाजिकानां दृष्टिः तावत्येव भवति। परन्तु पूज्याः भगवत्पादाः स्वकीये मोहमुद्गरस्तोत्रे पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहु दुस्तारे कृपया पारे पाहि मुरारे इति कथन द्वारा ऐसे कहते हैं। जनन मरणयोः मध्ये चक्रवत् परिभ्रमणमेव जीवस्य संसारः इति निरूपितवन्तः। अर्थात जनन मरण के बीच चक्र की तरह ये घूमता है।
यतः जातः जन्तुः मरणं प्राप्नोत्येव, जातस्य हि ध्रुवो मृत्युः, मृतश्च पुनः जनिं लभते। अतः अत्र विचारः शास्त्रेषु बहुधा निरूपितः वर्तते। तर्हि जन्तूनां जन्मनां किं कारणम् इति अत्र प्रश्नः उदेति। यतः कारण के बिना कोई भी कार्य नहीं हो सकती। शिवापराध क्षमापण स्तोत्रे भगवत्पादाः एवं निरूपयन्ति, यद्यपि सृष्टिकर्ता परमात्मा सृजति, परमात्मा ही सृष्टिकर्ता है, वैसा ही मानते हैं, मगर परम तेषां कर्मानुसारेण एव सृजति इति कथयन्ति। तत्र के परमात्मा स्वेच्छया न करोति। आदौ कर्म प्रसंगात् कलयति कलुषं मातृकुक्षौ स्थितं मां विण्मूत्रामेध्य मध्ये क्वथयति नितरां जाठरो जातवेदाः यद्यद्वै तत्र दुःखं व्यथयति नितरां शक्यते केन वक्तुं क्षन्तव्यो मे पराधः शिव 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 भो श्री महादेव शंभो। अत्र श्लोके जंतूनां सृष्टिः प्रति तैः पूर्वार्जितं कर्म एव कारणम् इति निरूपितं वर्तते। कर्म प्रसंगादिति, कर्म के कारण से ही जन्म होता है। वहाँ मातृकुक्षौ स्थितं मां विण्मूत्रामेध्य मध्ये क्वथयति नितरां जाठरो जातवेदाः। अत्यंत कलुषित स्थिति में होते हैं और वहाँ गर्भ की ये शाख इससे नितरां क्वथयति, शिशून् क्वथयति। यद्यद्वै तत्र दुःखं व्यथयति नितरां शक्यते केन वक्तुम्। गर्भावस्था में हम लोग बहुत दुख अनुभव करते हैं। वक्तु केन वक्तुम शक्यते, कोई भी बता नहीं सकता। क्षन्तव्यो मे पराधः शिव शिव भो श्री महादेव शंभो। अस्मिन् श्लोके गर्भावासस्य वेदनाकरी स्थितिः अपि चित्रिता वर्तते। तर्हि किमर्थं परमात्मा सृजति इति प्रश्नः अत्र उदेति। तत्र अस्य प्रश्नस्य च उत्तरं भगवत्पादानां शिवानन्दलहर्यां 66तमे श्लोके एवं निरूपितं वर्तते। क्रीडार्थं सृजति प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत्। शंभो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान् मामकरक्षणं पशुपते कर्तव्यमेव त्वया। इसी विषय में ब्रह्मसूत्र सूत्र भी है, मगर मैं इसका अर्थ बताता हूँ। क्रीडार्थम, परमात्मा क्रीडार्थम इमं प्रपंचम सृजति। क्रीडामृगाः ते जनाः, जनाः क्रीडामृगाः। यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत्। भगवत्पादाः कथयन्ति वयं क्रीडामृगाः, अतः अस्माभिः यत् कर्म क्रियते तत्
भवतः प्रीत्यैव भवति। शंभो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं। मया यत्कर्म क्रियते तत् तव संतोषस्य कारणमेव भवति इति। तस्मान् मामकरक्षणं पशुपते कर्तव्यमेव त्वया। अनुवर्तनं करोमि। शिवानंदलहर्यामेव नरत्वं देवत्वं नगवनमृगत्वं अशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननम्। ऐसे आचार्य हमको बोधित करते हैं। इत्यादिना कर्मवशात् यत्किमपि जन्म भवतु, अस्माकं कर्मवशादेव जन्म अभूत भवतु, हे भगवन् तव पादारविंद स्मरणानंदलहर्यां सदा मम मनः मग्नं भवतु इति प्रार्थयन्ति। एतावता जन्म विषयमधिकृत्य श्लोके केचन स्तोत्रे विद्यमानाः केचन श्लोकाः मया निरूपिताः। इतः परं भगवत्पादीय स्तोत्ररीत्या मरणस्वरूपं किञ्चित् विचारयामः। यतः जन्तूनां मरणमेव अतिभयङ्करं भवति। भगवत्पादाः मोहमुद्गरस्तोत्रे नलिनीदलगतजलमतितरलं तद्वज्जीवितमतिशयचपलम् इति जीवितम् अनिश्चितमिति सूचयित्वा तदनन्तरं यावत् पवनो निवसति देहे तावत् पृच्छति कुशलं गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये इति यावत्पर्यन्तं देहे वायुसञ्चारः भवति तावत्पर्यन्तमेव जीवितं। तदनन्तरं तस्य सहधर्मिणी अपि तत् मृतं देहं दृष्ट्वा भयमाप्नोति इति निरूपयन्ति। श्वासगत प्राणः, कलियुगे श्वासगत प्राणः इति कथयन्ति। भगवत्पादाः म्रियमाणानां मानवानां स्थितिं शिवभुजंगस्तोत्रे शास्त्रमर्यादानुसारेण विशेषतः बृहदारण्यकोपनिषदादि उपनिषत् प्रतिपादितरीत्या सम्यक निरूपितवन्तः। आचार्य जी का विशेष यही है, वेद और उपनिषद आधार में ही स्तोत्र रचना किए हैं। यदा कर्णरंध्रम व्रजेत कालवाहद्विषत् कंठ घंटा घणात्कारनादः वृषाधीशमारुह्य देवौपवाह्यं तदा वत्स माभीः इति प्रीणयत्वम्। मरणे समीपे स्थिते यमधर्मः स्ववाहनं महिषमारुह्य आगच्छति। तदा महिषस्य कंठे निबद्धानां घंटानां घणात्कारनादः श्रूयते। तदतीव भयंकरं। तेन भीतः भवेयम्। तस्मिन् काले हे देवा वृषवाहन मत्समीपमागत्य वत्सा माभिः इति मां समाश्वासया इति प्रार्थयन्ति। अत्र दुस्थितौ समाश्वासनं धैर्यं जनयति इति व्यावहारिकी दृष्टिः अपि दृश्यते। तत्रापि परमेश्वरस्य आश्वासनं विशिष्टमेव भवेदेव। तत्रैव उत्तरत्र यदा दुर्निवारव्यथोऽहं शयाने लुठन् निश्वसन् निःसृताव्यक्तवाणिः इत्यादिना मरणशय्यायां स्थितानां
दुस्थितिं निरूपयित्वा तदा मे गंगालंकृत शिवजटामण्डलस्य स्मरणं भवतु इति प्रार्थयन्ति। यतः सा माता गंगा सद्गतिं ददाति, सगरपुत्राणां सद्गतिं प्रादात्। दुस्थितौ मोक्षदायिनी अथवा उत्तमफलप्रदायिनी माता इति लोकप्रसिद्धिः अस्ति। एवमेव तस्मिन्नेव स्तोत्रे चतुर्विंशतितमे अयं यदा पश्यतां मामसौ वेत्ति नास्मान् अयं श्वास एवेति वाचो भवेयुः तदा भूतिभूषं भुजंगावनद्धं पुरारे भवन्तं स्फुटं भावयेयम् इति प्रार्थना वर्तते। अस्य अभिप्रायः एवमस्ति, हे देवा, यदा अहं विगतप्रज्ञः मरणशय्यायां भवामि तदा बान्धवाः मां परितः उपविश्य अयम् अस्मान् न वेत्ति, केवलं श्वास एव अस्ति इति ब्रुवन्ति। तदा विभूत्यालंकृतं भुजंगमविभूषितं भवन्तं भावयेयं तथा अनुग्रहं कुरु इति प्रार्थनां कुर्वन्ति। अयमंशः उपनिषत् प्रतिपादितः इति तु विदितमेव। मरणानन्तरं जीवस्य गतिः कीदृशी भवति इति तत्रैव स्तोत्रे उत्तरत्र एवं निरूपितं वर्तते अति मनोज्ञतया। यदा पारमच्छायमस्थानमद्भिः जनैर्वा विहीनं गमिष्यामि मार्गं तदा तं निरुन्धन् कृतान्तस्य मार्गं महादेव मह्यं मनोज्ञं प्रयच्छ। अस्य अभिप्रायः एवं भवति, मरणानन्तरं यमस्य मार्गे गन्तव्यं भवति। स च मार्गः ईदृशः भवति तस्य च अन्त एव नास्ति, एण्ड्लेस्। श्रान्तस्य विश्रान्तिप्राप्त्यर्थं कुत्रापि छाया न भवति, उपवेष्टुं स्थानमपि न भवति, तत्र जलं जनः किमपि न भवति। ईदृश भयंकर मार्गात् हे देवा मां पाहि, मुझे रक्षा करो। एवमेव तत्र मरण स्वरूपम् अत्यंत भयंकरम् इति निरूपितं वर्तते 6-7 श्लोकेषु। यदा रौरवादि स्मरन्नेव भीत्य, मया केवलम् उल्लेखनं मात्रं क्रियते। यदा रौरवादि स्मरन्नेव भीत्य व्रजाम्यत्र मोहं महादेव घोरं तदा मामहोनाथ कस्तारयिष्यति अनाथं पराधीनम् अर्धेन्दुमौले। शास्त्र पुराणादि ज्ञानेन रौरवादि नरकाणां स्वरूपं ज्ञातं मया। घोरं तत् स्मरन्नेव अत्र अहं मोहं गमिष्यामि, तस्मात् देवा मां रक्षा। मृतिभयचित्रणम् अस्मिन्नेव शिवभुजंगस्तोत्रे एवं निरूपितं वर्तते, अतीव मनोज्ञं वर्तते। इदानीं मृतिर्मे भवित्रीत्यहो संततं चिन्तया पीडितोऽस्मि। मम मरणम् इदानीं भविष्यति, इदानीं भवति इत्येव चिन्ता वर्तते भवति। कथं नाम मा भून् मृतौ भीतिरेषा, अस्मात् भयात् निवृत्तिः कथं भवति। नमस्ते गतीनां गते नीलकण्ठ। मम मरणम् इदानीं भवति, इदानीं भवति इति भीः सदा पीडां जनयति। इयञ्च पीडा मरणादपि अतिरिच्यते। मरणविषयिणी भीः मरणादपि भयंकरा वर्तते। अतः नीलकण्ठ त्वमेव मे गतिः इति। एवं सुब्रह्मण्यभुजंगस्तोत्रेपि निरूपणं वर्तते।
कृतान्तस्य दूतेषु चण्डेषु कोपात् दह दह छिन्दी भिन्धीति मां तर्जयत्सु मयूरं समारुह्य माभैरिति त्वं पुरशक्तपाणिर्ममायाहि शक्तिपाणिर्ममायाहि शीघ्रं। यमदूतः कोपात् मत्समीपमागत्य इमं छिन्दी भिन्दी इति तर्जनं कृतवत्सो, हे कार्तिकेय, शक्त्यायुध सहितः त्वं मयूरमारुह्य, उसका वाहन मोर, मयूरमारुह्य मत्समीपमागत्य मां रक्ष। यतः यमदूतैः मां रक्षितुं त्वमेव समर्थः इति अत्र निरूपितं वर्तते। एवं भगवत्पादैः श्रीरामभुजङ्गस्तोत्रे एवं वर्णनं कृतं वर्तते। पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन्त्यन्वहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यतोऽन्त्ये। ये नराः सदा रामं भजन्ते ते अन्ते तमेव लभन्ते, तथा तेषाम् अंतकालेपि भयंकरं यमदर्शनं न संजायते इति अस्य अभिप्रायः। अयं जनन मरण रूपः संसारः देवाधिदेवानामपि अपरिहार्यः। देवताओं को भी मरण जनन होता है इति भगवत्पादाः शास्त्रमर्यादानुसारेण शिवानन्दलहर्यां निरूपितवन्तः। जननी मृत्युयुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र। अजनिम् अमृतरूपं साम्बमीशं भजन्ते य इह परमसौख्यं ते हि धन्या लभन्ते। देवाः अपि जननमरणयुताः एव, परं तेषां कालमर्यादा मानवानामपेक्षया अधिका भवति। जननमरणरहितः परमात्मा एक एव इति अत्र निरूपितं वर्तते। उत्तरत्र अवतार विचारे भगवान् तदा तदा लीला मानुष विग्रहः भवति। लीलार्थं मानुष विग्रहवान् भवति, मानव रूप धारण करते हैं। सः स्वभक्तान् रक्षितुं बहून् अवतारान् कृतवान् इति पुराणादिग्रन्थैः ज्ञायते। इमं विचारं भगवत्पादाः स्तोत्रेषु तत्र तत्र प्रदर्शितवन्तः। उदाहरणार्थं विष्णुषट्पदी स्तोत्रे मत्स्यादिभिरवतारैः अवतारवतावता वसुधां परमेश्वर परिपाल्यो भवता भवतापभीतोऽहम् इति। हे भगवन्, भवान् मत्स्य कूर्मादिभिः अवतारैः तदा तदा भूरक्षणं कृतवानसि। अहं तु संसारतापात् भीतोऽस्मि, अतः त्वं मां परिपालय इति प्रार्थना वर्तते। एवं लक्ष्मीनृसिंह करावलम्बनस्तोत्रे संसारसागर निमज्जनमुह्यमानं दीनं विलोक्य विभो विलोकय विभो करुणानिधे मां प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलंबम। संसारे निमग्नोऽस्मि, त्वन्तु भक्तश्रेष्ठ प्रह्लादस्य दुःख दूरीकरणाय नृसिंहावतारवान् कृतवानसि, अतः माम् अवतार विशेषेण वा रक्ष इति प्रार्थना। एवं शिवानन्दलहर्यामपि वर्तते। बाणत्वं वृषभत्वम् अर्धवपुषा भार्यात्वम् आर्यापते घोणित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ इत्यादिना शिवस्य बहुविधावताराः अत्र वर्णिताः वर्तन्ते। एवं जननमरणादिज्ञानेन सामाजिकानाम् अस्माकं किं प्रयोजनं भवति इत्यत्र किञ्चित् विचारयामः।
यद्यपि बहूनि प्रयोजनानि दृश्यन्ते तत्र प्राधान्येन द्विविधानि प्रयोजनानि सन्ति इति वक्तुं वयं शक्नुमः। एकं पारलौकिकम् अपरञ्च ऐहिकमिति। गतेषु अनेकेषु जन्मसु अनुष्ठितैः शुभैः कर्मभिः इदानीम् उत्तमं मानवजन्म लब्धम्। अस्य सार्थक्यम् अस्माभिः सम्पादनीयं भवति, अन्यथा लब्धः सदवकाशः हस्ताच्युतो भवेत्। अर्थपूर्वकाणां स्तोत्राणां पठनेन जन्ममरणयोः वास्तविकं स्वरूपं किमिति ज्ञानं जायते। तेन वयं किं कर्तुं शक्नुमः इत्यपि उपायः ज्ञायते। तेन मरणविषये विशेषतः यद्भयं वर्तते तत् दूरीकर्तुं वयं प्रभवामः। प्राप्तस्य जन्मनः स्तोत्रपारायणादि अनुष्ठानेन सार्थक्यं साधयितुं वयं प्रभवामः। एवं करणेन उत्तरत्र इतोपि उत्तमं जन्म वा लभ्यते इति शास्त्रं बोधयति। तावता अस्य जन्मनः सार्थक्यं वर्तते। एवं जन्मान्तरेषु वा वयं परमानन्दस्वरूपं लप्स्यामहे, तन्मार्गे एव भवामः। न केवलं पारमार्थिकमेव प्रयोजनम् अपितु ऐहिकमपि प्रयोजनं वर्तते इति भगवत्पादाः तत्र तत्र बोधितवन्तः। उदाहरणार्थं लौकिकी प्रयोजन भी है। श्री सुब्रह्मण्य भुजंग स्तुतौ अपस्मार कुष्ठ क्षयार्ष प्रमेह ज्वरोन्माद गुल्मादि रोगा महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते इति स्तुतिं कृत्वा एतेन अपस्मारादयः महारोगाः अपि विनश्यन्ति। भूतप्रेतादि दुष्टचेष्टितानि अपि विनष्टानि भवन्ति इति पूज्याः सूचितवन्तः। एवं भगवत्पादाः सामाजिकानां दुःखदूरीकरणमेव मनसि निधाय तेषां कृते अत्यन्तं सुलभं सरलञ्च मार्गं दर्शितवन्तः। अयमेव स्तोत्रपठनमार्गः। एतेन आनन्दावाप्तिः, शान्तिः, चित्तशुद्धिश्च लभ्यते इत्यत्र फलभाजः सज्जनाः एव प्रमाणम्। एवं श्री शंकरभगवत्पादानां लक्ष्यं तु एकमेव, तच्च सर्वेषाम् उद्धरणम्। अतः स्तोत्रपारायणरूपं सरलं मार्गं प्रदर्शितवन्तः। किञ्च अस्मिन् मार्गे प्रवर्तितुं सर्वेपि अधिकारिणः। अत्र किमपि तारतम्यं नास्ति इत्यपि करुणालयाः भगवत्पादाः सुब्रह्मण्यभुजंगे सूचितवन्तः। श्लोकस्तु एवमस्ति: मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणाम् अन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने इति। अस्य अयम् अभिप्रायः। भक्तानां विषये देवाः समदृष्ट्या अभीष्टप्रदाः भवन्ति। ते मुनियो वा सन्तु उताहो अन्त्यजा वा सन्तु, तेषां स्वार्थम् अर्थात् अभीष्टं दास्यन्ति एव इति। एवं लोकानां समेषाम् उद्धरणार्थं कृतावताराः श्री शंकरभगवत्पादाः इत्यत्र संशयस्य लेशोपि नास्ति। तादृश महापुरुषाणां स्तोत्रसाहित्ये जनमरणादिस्वरूपं यत् निरूपितं वर्तते तस्य गन्धलेशमात्रं मया अद्य तत्र भवतां पुरतः स्थापितं वर्तते। अत्रत्याः गुणाः एव स्वीकर्तव्याः, दोषाश्च क्षमापणीयाः इति प्रार्थयामि। तैः उपदिष्टमार्गे यथाशक्ति प्रवर्तिताः सन्तः वयमपि मृत्युञ्जयाः भवेम इति उक्त्वा विरमामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।